सिंहादुत्थाय कोपाद्धडधडधडद्धावमान भवानि शत्रूणां शस्त्रपाते तडतडतडत्रोटयन्तीं शिरांसि तेषां रक्तं पिबन्तीं घुघुटघुटघुटत् घोटयन्ती पिशाचीं तृप्तां तृप्तां तर्पयन्तीं खगदखदखदत् भैरवीनः पुनातु तृप्तां तृप्तां तर्पयन्तीं खगदखदखदत् भैरवीनः पुनातु भैरवीनः पुनास्फटानम् अन्यान्यं द्रष्टद्रष्टारडरटनरडोडम्बरूडम्बराढ्या झम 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 झङ्क झङ्का झिमित झिमि झिमा झङ्क झङ्कार घोरा कायध्वङ्कालकालः ककितकिलकिला चक्रहस्तोऽनृसिंहः कायध्वङ्कालकालः ककितकिलकिला चक्रहस्तोऽनृसिंहः ब्रह्माण्डं दारुदण्डं दरपिटदरटं दर्पदण्डानृदण्डम् डिम्भिर्डिम्भिर्डिडम्भिर्डहमसिडहसाडम्बरोडम्बराढ्या तुल्यं तुल्यं वितुल्यं गमगमकुङ्कुमलेपिताङ्गं शुभाङ्गम् एतदभे पुण्यतीर्थे प्रघटघटरवो पातु नो नारसिंहः एतदभे पुण्यतीर्थे प्रघटघटरवो पातु नो नारसिंहः चैतन्यं च मनं मनं मनमनो मानं मनं मानसम् मायाज्वारधवं धवं धवधवं धावं धवं माधवं स्वाहाचारचरं चरं चरचरं चारं चरं वाचरं वैकुण्ठाधिभवं भवं भव भवं भावं भवं शाम्भवं भावं भवं शाम्भवं भो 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 भुजङ्गं प्रलयरवरं प्रज्वलज्ज्वालमालम् खर्जर्जं खर्जदुर्जङ्घ्य च खच खचिपखर्जदुर्जयन्तौ भूभागं भोगभागं गगगगगगनं गर्भमर्त्युर्ग्रगण्डम् स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां परमात्मने पातु मां परमात्मने क्षीरोदण्डप्रदेशे शुचिमणिबिलसत्सैकतैर्मौक्तिकानाम् मालाक्लृप्तसनस्थस्फटिकमणिनिभयैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनेय धरिनलिनगदा सङ्घपाणिर्मुकुन्दः आन्धीनः पुनेय धरिनलिनगदा शङ्खपाणिर्मुकुन्दः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः गोकाण्डं वारुणाण्डं डमरुचिरुचिरं तत्पराण्डं पराण्डं डिं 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 डहमपि डहमयझं प्रझं प्रयश्च सम्प्रये त्रय्यास्त्रय्या त्रितया कुकुकुकुकुमां कुङ्कुमां कुङ्कुमाङ्कम् एतत्ते नित्यमुक्तो गहतु गहगहं पातु मां नारसिंहः एतत्ते नित्यमुक्तो गहतु गहगहं पातु मां नारसिंहः पातु मां नारसिंहः मूललक्ष्मी नृसिंह भगवान् की जय।